हनुमान ध्यानम्। अतुलितबलधामं स्वर्णसौलभं देहं दनुजवन कृशानुज्ञानिनमग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। गोष्पदीकृतवारांसीं मशकीकृतराक्षसं रामायणमहामालां रत्नवदें नीलात्मजयम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसतकम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियबुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। हनुमान ध्यानम्। अतुलितबलधामं स्वर्णसौलभं देहं दनुजवन कृशानुज्ञानिनमग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। गोष्पदीकृतवारांसीं मशकीकृतराक्षसं रामायणमहामालां रत्नवदें नीलात्मजयम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसतकम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियबुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। हनुमान ध्यानम्। अतुलितबलधामं स्वर्णसौलभं देहं दनुजवन कृशानुज्ञानिनमग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। गोष्पदीकृतवारांसीं मशकीकृतराक्षसं रामायणमहामालां रत्नवदें नीलात्मजयम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसतकम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियबुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। हनुमान ध्यानम्। अतुलितबलधामं स्वर्णसौलभं देहं दनुजवन कृशानुज्ञानिनमग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। गोष्पदीकृतवारांसीं मशकीकृतराक्षसं रामायणमहामालां रत्नवदें नीलात्मजयम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसतकम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियबुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। हनुमान ध्यानम्। अतुलितबलधामं स्वर्णसौलभं देहं दनुजवन कृशानुज्ञानिनमग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। गोष्पदीकृतवारांसीं मशकीकृतराक्षसं रामायणमहामालां रत्नवदें नीलात्मजयम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसतकम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियबुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। हनुमान ध्यानम्। अतुलितबलधामं स्वर्णसौलभं देहं धनुजवनकृशानुज्ञानिनमग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। गोष्पदीकृतवारांसीं मशकीकृतराक्षसं रामायणमहामालां रत्नवदें नीलात्मजयम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियबुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। हनुमान ध्यानम्। अतुलितबलधामं स्वर्णसौलभं देहं धनुजवनकृशानुज्ञानिनमग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। गोष्पदीकृतवारांसीं मशकीकृतराक्षसं रामायणमहामालां रत्नवदें नीलात्मजयम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियबुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि।